वामे करे वैरिविधां वहन्तम् शैलं परे शृङ्खलहारिटङ्कम् दधारमच्छच्च वियज्ञसूत्रम् भजे ज्वलत्कुण्डलमाञ्जनेयम् संवीतकौपीनमुदञ्चिताङ्गुलिम् समुज्ज्वलन्मौञ्जिमथोपवीतिनम् सकुण्डलम् लम्भिशिखासमावृतम् तमाञ्जनेयम् शरणम् प्रपद्ये आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादगतोत्पातनाशनाय नमो नमः। सीतावियुक्त श्रीरामशोकदुःखभयापः तापत्रितयसंहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तकर्तव्यभ्रान्तचेतसाम् शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्निरुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहम् शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकम् कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्रगोचर भीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत्क्वचित् सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्धसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेत् जयम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यविमुच्यते नात्र कार्या विचारणा। मर्कटेशमहोत्साह सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भो हरे। वामे करे वैरिविधां वहन्तम् शैलं परे शृङ्खलहारिटङ्कम् दधारमच्छच्च वियज्ञसूत्रम् भजे ज्वलत्कुण्डलमाञ्जनेयम् संवीतकौपीनमुदञ्चिताङ्गुलिम् समुज्ज्वलन्मौञ्जिमथोपवीतिनम् सकुण्डलं लम्भिशिखासमावृतम् तमाञ्जनेयं शरणं प्रपद्ये आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादगतोत्पातनाशनाय नमो नमः। सीतावियुक्त श्रीरामशोकदुःखभयापः तापत्रितयसंहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां
रामप्राणात्मने नमः। संसारसागरावर्तकर्तव्यभ्रान्तचेतसाम् शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्निरुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहम् शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकम्। कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्रगोचर भीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत्क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्धसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेज्जयम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यविमुच्यते नात्र कार्या विचारणा। मर्कटेशमहोत्साह सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भो हरे।